श्री आदित्य हृदय स्तोत्रम। ततो युद्ध परिश्रांतम समरे चिंतया स्थितम रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम देवतस्य समागम्य दुष्टुं भयागतो रणम् उपागम्य ब्रवीद्राम मगस्तयो भगवान् ऋषिः रामबाहो महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वस्य समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम् जपावहं जपे नित्यं शय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमनन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हनपाम्पतिः पितरो वस्वः सन्ध्या हानस्विनो मरुतो मनुः वायुर्विहीन प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिर्दस्वः सहस्तार्चिर् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तवष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिर स्तप्नो भास्करो रविः अग्रिर्गर्भो अजिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगजुः सामपारगः घनवृष्टिरपां मित्रो विञ्जवीथिपवलङ्गमः आपतिमण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराणा मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षशाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः किञ्चिन् न वसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवस्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वात्मवान् तिरिराज्ञ शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवन्द्यत्रिक्षरामं मुदित मनः परं प्रहक्ष्यमाणः निशिचरपतिं संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतस्य समागम्य दुष्टुं भयागतो रणम् उपागम्य ब्रवीद्राम मगस्तयो भगवान् ऋषिः रामबाहो महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वस्य
समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपावहं जपे नित्यं शय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमनन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हनपाम्पतिः पितरो वस्वः सन्ध्या हानस्विनो मरुतो मनुः वायुर्विहीन प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिर्दस्वः सहस्तार्चिर् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तवष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिर स्तप्नो भास्करो रविः अग्रिर्गर्भो अदिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिपवलङ्गमः आपतिमण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रह ताराण मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्षशाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः किञ्चिन् न वसीदति राघवः पूज्यश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवस्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वात्मवान् तिरिराज्ञ शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवन्द्यत्रिक्षरामं मुदित मनः परं प्रहक्ष्यमाणः निशिचरपतिं संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतस्य समागम्य दुष्टुं भयागतो रणम् उपागम्याब्रवीद्राम मगस्तयो भगवान् ऋषिः रामबाहो महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वस्य समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपावहं जपे नित्यं शय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमं रश्मिमनन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरम्
सर्वदेवात्मको होश तेजस्वी रश्मि भावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हनपाम्पतिः पितरो वस्वः सन्ध्या हानस्विनो मरुतो मनुः वायुर्विहीन प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिर्दस्वः सहस्तार्चिर् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तवष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिर्स्तप्नो भास्करो रविः अग्निर्गर्भो अदिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिपवलङ्गमः आपतिमण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जय भद्राय हर्षशाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्म प्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः किञ्चिन् न वसीदति राघवः पूजयश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवस्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वात्मवान् तिरिरात्म्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवन्द्यत्रिक्षरामं मुदित मनः परं प्रहक्ष्यमाणः निशिचरपतिं संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतस्य समागम्य दुष्टुं भयागतो रणम् उपागम्याब्रवीद्राम मगस्तयो भगवान् ऋषिः रामबाहो महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वस्य समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जपावहं जपे नित्यं शय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमम् रश्मिमनन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको होश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हनपाम्पतिः पितरो वस्वः सन्ध्या हानस्विनो मरुतो मनुः वायुर्विहीन प्रजाप्राण
ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिर्दस्वः सहस्तार्चिर् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तवष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिर्स्तप्नो भास्करो रविः अग्निर्गर्भो अदिते पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋगजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिपवलङ्गमः आपतिमण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्षशाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः किञ्चिन् न वसीदति राघवः पूजयश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागतस्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवस्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वात्मवान् तिरिराज्ञ शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवन्द्यत्रिक्षरामं मुदितमनः परं प्रहक्ष्यमाणः निशिचरपतिं संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतस्य समागम्य दुष्टुं भयागतो रणम् उपागम्याब्रवीद्राम मगस्तयो भगवान् ऋषिः रामबाहो महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वस्य समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जपावहं जपे नित्यं शय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमम् रश्मिमनन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको होष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हनपाम्पतिः पितरो वस्वः सन्ध्या हानस्विनो मरुतो मनुः वायुर्विहीन प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिर्दस्वः सहस्तार्चिर् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तवष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिर्स्तप्नो भास्करो रविः
अग्रिर्गर्भो अदिते पुत्रः शङ्कः शिशिरनासनः व्योमनाथस्तमो भेदी ऋगजुः सामपारगः घनवृष्टिरपामित्रो विञ्जवीथीपवलङ्गमः आपतिमण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्षशाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः किञ्चिन् न वसीदति राघवः पूजयश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागतस्यो जगाम च यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवस्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वात्मवान् तिरिरात्म शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवन्द्यत्रिक्षरामं मुदित मनः परं प्रहक्ष्यमाणः निशिचरपतिं संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं देवतस्य समागम्य दुष्टुं भयागतो रणम् उपागम्याब्रवीद्राम मगस्तयो भगवान् ऋषिः रामबाहो महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वस्य समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जपावहं जपे नित्यं शय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमन मायुर्वर्धनमुत्तमम् रश्मिमनन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयश्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको होष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो हनपाम्पतिः पितरो वस्वः सन्ध्या हानस्विनो मरुतो मनुः वायुर्विहीन प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिर्दस्वः सहस्तार्चिर् सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्तवष्टा मार्तण्ड अंशुमान् हिरण्यगर्भः शिशिर स्तप्नो भास्करो रविः अग्रिर्गर्भो अदिते पुत्रः शङ्कः शिशिरनासनः व्योमनाथस्तमो भेदी ऋगजुः सामपारगः घनवृष्टिरपामित्रो विञ्जवीथीपवलङ्गमः आपतिमण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणां
मदिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्षशाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषाम्पतये नमः तप्तचामीकराभाय वहन्ये विश्वकर्मणे नमस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सर्जति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः किञ्चिन् न वसीदति राघवः पूजयश्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं वधिष्यसि एवमुक्त्वा तदागतस्यो जगाम च यथा गतम् एतत् श्रुत्वा महातेजा नष्टशोको भवस्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षं वात्मवान् तिरिरात्म्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविरवन्द्यत्रिक्षरामं मुदित मनः परं प्रेहक्ष्यमाणः निशिचरपतिं संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति। इति श्री आदित्यहृदयं स्तोत्रं सम्पूर्णम्।